ओम अस्य श्री शिवरक्षा स्तोत्रमन्त्रस्य याज्ञवल्क्य ऋषिः श्री सदाशिवो देवता अनुष्टुप् छन्दः श्री सदाशिवप्रीत्यर्थे शिवरक्षा स्तोत्रजपे विनियोगः चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गंगाधरः शिरः पातु बालं मर्तेन्दुशेखरः नयने मैनध्वंसी कर्णो सर्पविभूषणः घ्राणं पातु पुरारातिर्मुखं पातु जगत्पतिः जिह्नां वागीश्वरः पातु कन्दरां शिधि स्कन्दरः श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वदुरन्धरः भुजौ भूभारसंहर्ता करो पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटी व्याघ्राजिनाम्बरः शक्तिनी पातु दीनाथ शरणागतवत्सलः ऊरुः महेश्वरः पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः चरणो करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतिपिशाचाद्य स्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायान्ते शिवनामाभिरक्षणात् अभयङ्करनामेतं कवचं पार्वतीपतेः भक्त्या विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्था लिखत्।